ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र 39 पाठः अथवा 39 पाठः प्रवृत्तः। अस्मिन् पाठे तत्र सर्वादौ वयं ततोसस्सावनञ्चयोः इति सूत्रगतान्तत्वेन त्यद् इति शब्दः यः पठितः तस्य रूपाणि सेह त्यौ त्ये त्यं त्यौ त्याम् इत्यादीनि साधितवन्तः। तत्र ततोसस्सावनञ्चयोः इत्यनेन सूत्रेण सौ परतः सत्त्वविधानम् अस्माभिः दृष्टम्। अन्येषु च अपि रूपेषु अत्र सामान्येन मुख्यः व्युत्पत्ति पक्षः अथवा मुख्यः तत्र व्युत्पत्तिक्रमः अस्माभिः स्मृतः। सर्वाणि च रूपाणि साधितानि। तदनन्तरं तद् इति शब्दः स्वीकृतः। यतोहि दकारान्ताः हलन्तपुल्लिङ्गे अपि दकारान्ताः अस्माभिः पठ्यमानाः वर्तन्ते इति कृत्वा तत्र तद् शब्दस्य सह तौ ते तं तौ तान् इत्यादीनि रूपाणि साधितानि। अत्रापि ततोसस्सावनञ्चयोः इत्यनेन सूत्रेण सौ परतः सकारादेशः दृष्टः। ततः परमसः परमतौ परमते इति इमानि नाम तदन्तात् अपि सत्वम् अत्वादिकं च भवति इति तदर्थं कर्मधारयस्य अपि इदम् उदाहरणं तत्र दृष्टं। नाम कर्मधारय समासनिष्पन्नमपि उदाहरणमिदं दृष्टं। ततः द्विपर्यन्तानाम् एव इष्टिः इत्यस्य अत्र अनुवर्तनं भवति। तस्मात् युष्मच्छब्दस्य यः तकारः भवति त्वाहौसौ इत्यनेन यः लभ्यते तस्य तकारस्य सौ परतः सत्त्वं न भवति, अन्यथा स्वम् इति अनिष्टं रूपं भवति। युष्मच्छब्दः तु तत्र द्विपर्यन्तेषु नान्तर्भवति इति कृत्वा अस्य सौ परतः सत्त्वं न भवति, तकारस्य सकारादेशः न भवति इत्यर्थः इति तत्र अस्माभिः पठितं। किञ्च तत्र त्वाहौसौ इत्यत्र तकारोच्चारणसामर्थ्यादेव तत्र त्वम् इत्यत्र यः तकारः तस्य तकारस्य स्थाने सकारादेशः न भवति इति तत्र न वक्तव्यम् इत्युक्तं। कुतः? यतोहि अतित्वम् इति गौणे अपि तत्र तकारस्य सकारादेशः न स्यात्। तदर्थं तत्र त्वाहौसौ इत्यत्र पठितस्य तकारस्य चारितार्थ्यं भवति इति तत्र उक्तम्। अतः तस्य सामर्थ्यं मुख्ये नाम तत्र अनुपसर्जने युष्मच्छब्दे तु न भवति, यतोहि तस्य अन्यत्र चारितार्थ्यं वर्तते इत्युक्तं। किञ्च अत्रैव क्रमे संज्ञोपसर्जनीभूतासु सर्वादयः इति यः नियमः तस्यापि स्मारणं कृतं। संज्ञाशब्दः त्यद् यदि वर्तते उपसर्जनत्वेन च त्यद् इति शब्दः प्रयुज्यमानः वर्तते तर्हि तस्यापि तत्र सत्त्वं न भवति इति तत्र उक्तम्। नाम तत्र त्यद् त्यदौ त्यदः अतित्यद् अतित्यदौ अतित्यदः इत्यादीनि रूपाणि च साधितानि। ततः तत्र यद् इति शब्दः अस्माभिः पठितः। सर्वादिगणे यः पठितो भवति तस्य यः यौ ये यं यौ यान् इत्यादीनि रूपाणि अत्र पुल्लिङ्गे साधितानि। तदनन्तरम् एतद् इति शब्दः स्वीकृतः। एतद् एतौ एते एतम् एतौ एतान् इत्यादीनि रूपाणि अस्य शब्दस्यापि तत्र साधितानि। ततः द्वितीयाटौ स्वेनः इत्यत्र अस्माभिः एतत् शब्दस्य सम्बन्धः पठितः। तत्र नाम
एतदस्त्रतसोस्त्रतसौ एतदस्त्रतसोस्त्रतसौ एवमेव खलु सूत्रम् समग्रं सूत्रं तु तदेव तत्र एतदस्त्रतसोस्त्रतसौ जानुदात्तौ इत्येवं भवति तच्च तद्धितेषु पठिष्यते इति उक्तमेव तस्मात् एतत् इत्यस्यापि तत्र अनुवर्तनं भवति ततः तत्र तस्यापि एनादेशः भवति इति कृत्वा अन्वादेशे तु एनम् एनौ एनान् एनेन एनयोः एनयोः इत्यादीनि रूपाणि भवन्ति इति तत्र तानि रूपाणि अस्माभिः मूले एव दृष्टानि ततः तत्र अग्रिमं सूत्रम् अस्माभिः पठितं तत्र ङे प्रथमयोरम् इति यद्यपि एतावता शब्दचतुष्टयं साधितं ततः अनन्तरम् इदानीं युष्मद् इति शब्दः अस्मद् इति च शब्दः यः तकारान्तः सर्वादिगणे पठितः भवति तयोः उपक्रमः कृतः वर्तते सिद्धेः तत्र ङे प्रथमयोरम् इति सूत्रं तदर्थं पठितं युष्मदस्मद्भ्यां परस्य ङे इत्येतस्य प्रथमाद्वितीययोः अमादेशः स्यात् इति तत्र सूत्रस्य अर्थः पठितः किञ्च तत्र सप्तमाध्यायस्य प्रथमपादस्य तु इदं सूत्रं प्रवृत्तं तत्रैव सप्तमाध्यायस्य द्वितीयस्य पादस्यापि तत्र अस्माभिः सूत्रं तत्र पठितम् अधिकारसूत्रं मपर्यन्तस्य इति अतः तत्र सप्तमाध्यायस्य द्वितीयपादस्य एवं सत्यं नाम अयम् अधिकारः भवति इतः अग्रे यद् युष्मत्शब्दविषये अस्मद्शब्दविषये च अस्माभिः कथयिष्यते तत् कार्यं मपर्यन्तस्य भविष्यति इति तत्र उक्तं सम्यक् ततः तत्र सूत्रम् अस्माभिः अग्रे पठितुम् आरब्धम् इतः प्राक्तनसूत्रेण तु ङे प्रथमयोरं नाम ङे इति परतः यदा भवति प्रथमाविभक्तिः प्रथमा द्वितीया च विभक्तिः यदा परतः भवति तदा तेषां स्थाने अमादेशः भवति अर्थात् ङे इत्यस्य स्थाने सु औजस् अम् और्षस् एतेषां च स्थाने तत्र अम् इति आदेशः भवति तच्च रूपसिद्धिवेलायाम् अनुपदमेव पठिष्यते तत्र प्रक्रियायामपि उक्तमेव युष्मद् अम् अस्मद् अम् इति स्थितं अमादेशानन्तरम् एषा स्थितिः लब्धा भवति इति व्याख्यात्रापि उक्तं तदनन्तरम् अत्र अग्रिमं कार्यं कर्तव्यं भवति अग्रिमस्य कार्यस्य च विधानाय तत्र सूत्रं त्वाहौसौ इति अस्माभिः आरब्धम् अस्य सूत्रस्य केवलः अस्माभिः विभक्तिनिर्देशः एव गतपाठे कृतः आसीत् नाम त्वाहौ इति तत्र प्रथमाविभक्तेः द्विवचनान्तं रूपं भवति सौ इति तु सप्तम्यन्तं भवति तावदेव इति एतावान् विषयः अस्माभिः तत्र गतपाठे पठितः अयञ्च ऊनचत्वारिंशः पाठः अस्माकं क्रमे सम्पन्नः अधुना तावत् हलन्तपुल्लिङ्गप्रकरणस्य अस्य अस्माकं क्रमे चत्वारिंशः पाठः अथवा चत्वारिंशत्तमः पाठः अत्र आरब्धो भवति तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः याः अस्माभिः पठिताः ताः एकवारं पठामि तदाह युष्मदस्मद्भ्याम् इत्यादिना सोरमादेशे कृते न विभक्तौ इति मस्य नेत्वं युष्मद् अम् अस्मद् अम् इति स्थितम् अधिकृत्येति कार्याणि वक्ष्यन्ते इति शेषः अर्थात् इदम् अधिकारसूत्रविषये उक्तम् ततः
त्वाहौ सौ इति इतः अग्रे पठनीयमस्ति। कथयति व्याख्याता त्वश्च अहश्च त्वाहौ इति। तत्र इतरेतरयोगद्वन्द्वः भवति। समीचीनं। मपर्यन्तस्य इत्यधिकृतं तत्र प्रकृते सूत्रक्रमः यः भवति एवं खलु। मपर्यन्तस्य युवावौ द्विवचने यूयवयौजसि त्वाहौ सौ इत्येवं रीत्या सूत्राणि सन्ति। अतः अष्टाध्याय्याः क्रमः नूनमेव अत्र स्मर्तव्यः, येन स्पष्टता स्यात्। अस्तु, ततः कथयति मपर्यन्तस्य इत्यधिकृतं युष्मदस्मदोरनादेशे इति सूत्रम् इतः अपि पूर्वं वर्तते। मपर्यन्तस्य इतः पञ्चशाणि सूत्राणि वयं पूर्वं यदि गच्छामः एवं खलु। ईदासः अष्टन आविभक्तौ रायो हरि युष्मदस्मदोरनादेशे द्वितीयायाञ्च प्रथमायाश्च द्विवचने भाषायां योचि शेषे लोपः मपर्यन्तस्य। तर्हि तत्र पठितं खलु मध्ये किं प्रथमायाश्च द्विवचने भाषायां नैव, ततः अपि पूर्वं द्वितीयायाञ्च ततः अपि पूर्वं युष्मदस्मदोरनादेशे इत्यतः, नाम तस्मात् सूत्रात् व्याख्यातारं पश्यन्तु। इत्यतः युष्मदस्मदोः इत्यनुवर्तते, नाम इति द्वयोः अनयोः न, यद्यपि पदमेकमेव परन्तु शब्दद्वयस्य प्राप्तिः भवति। युष्मदस्मदोः इति पदस्य अनादेशे इत्यस्यापि पदस्य तत्र अनुवर्तनं भवति इत्युच्यते। तदाह युष्मदस्मदोरित्यादिना मूले पश्यन्तु। त्वाहौ सौ इति उक्त्वा मूले उक्तं युष्मदस्मदोः मपर्यन्तस्य युष्मद् अस्मद् एवं खलु। अनयोः द्वयोः मपर्यन्तः भागः अस्माभिः साक्षात् द्रष्टुं शक्यते। मपर्यन्तः यः भागः वर्तते युष्म अस्म एवं खलु, तद्वर्जं कः भागः अवशिष्यते अद् इत्येव एवं खलु। अतः तावतः भागस्य इति भावः। कथयति यद्यप्यत्र नैव सूत्रार्थः पुनः द्रष्टव्यः। किमुक्तं युष्मदस्मदोः मपर्यन्तस्य त्वा अह इत्येतौ आदेशौ स्तः एवं खलु। कदा सौ परे इति व्याख्यात्र तत्र नैव अनादेशे इत्यस्य अनुवर्तनं नास्ति। व्याख्यात्रा तु उक्तं युष्मदस्मदोरनादेशे इत्यतः युष्मदस्मदोः इति अनुवर्तते। स्पष्टं स्पष्टं। मम भ्रान्तिः जाता आसीत् यत् अनादेशे इत्यपि उक्तं वा इति अनुवर्तनाय। न, तस्य अपेक्षा नास्ति। अत्र युष्मदस्मदोः इत्यनयोः एव पदयोः अनुवर्तनम् उक्तं वर्तते। अनादेशे इत्यस्य तु अनुवर्तनं न भवति। समीचीनं। ततः मपर्यन्तस्य त्वा अह इति एतौ आदेशौ भवतः। इदं कार्यमपि सौ परतः अस्ति। सुप्रत्ययः यदा परतः भवति तदा। तर्हि युष्म शब्दस्य मपर्यन्तस्य त्व इति आदेशः कृतः। का स्थितिः लब्धा? व्याख्याता कथयति त्व अद् अम्। अद् तु तथैव तिष्ठति खलु, यतः मपर्यन्तस्य एव अयम् आदेशः उक्तः वर्तते। एवमेव अह अद् अम् अस्मत् शब्दे अपि तत्र मपर्यन्तस्य अह इति आदेशः कृतः। अतः अह अद् अम् इति लब्धं भवति। कथयति इति स्थितं, एषा स्थितिः तत्र लभ्यते। अग्रे कथयति यद्यप्यत्र त्वमावेकवचने इत्येव युष्मदशब्दस्य त्वादेशः सिद्धः। एवं खलु। भवन्तः त्वाहौ सौ अष्टाध्यायीं पश्यन्तः सन्ति इति।
तत्रैव अग्रे सूत्रमस्ति तुभ्यमह्यौ ङै तव ममौनसि त्वमावेकवचने। एवं खलु 97 सूत्रं तद् भवति। तत्र अवधानं कुर्मः। एवं खलु तर्हि व्याख्याता कथयन्नस्ति यद्यप्यत्र त्वमावेकवचने इत्येव युष्मद्शब्दस्य त्वादेशः सिद्धः। तर्हि तस्य कः अर्थः? त्वमावेकवचने किं कथयति इति चेत् एकस्य उक्तौ युष्मदस्मदोः मपर्यन्तस्य त्वमौ स्तः कदा विभक्तौ इति। तत्र एकस्य एव विवक्षा स्यात् इत्युच्यते। कथयति तथापि कथयति युष्मान् अतिक्रान्तः अतित्वम् इत्यत्र त्वादेशार्थम् इह युष्मदः त्वविधानम्। एवं खलु किमुक्तं त्वाम् अतिक्रान्तः नैव युष्मान् अतिक्रान्तः बहुवचने युष्मान् इति बहुवचने स्वीकृतः वर्तते विग्रहे प्रयोगः युष्मान् अतिक्रान्तः अतित्वं परन्तु सिद्धं रूपं तु एकवचने एव भवति खलु। इति त्वादेशार्थमिह युष्मदः त्वविधानम् इति। अपि च युष्मत्शब्दविषये इदं चिन्त्यमानं वर्तते न तु अस्मदशब्दविषये। एवं खलु नाम युष्मत्शब्दे तु युष्मत्शब्दस्य तु मपर्यन्तस्य त्वमावेकवचने इत्यनेन एव त्वादेशः भवितुम् अर्हति स्म। तथापि युष्मान् अतिक्रान्तः अतित्वम् इत्यत्र अपि त्वादेशः भवतु एतदर्थमस्मिन् सूत्रे युष्मत्शब्दस्य ग्रहणं कृतं वर्तते। तदेव कथयति युष्मदस्त्वविधानम्। अतित्वम् इत्यत्र त्वादेशार्थम् इह युष्मदस्त्वविधानम्। अग्रे कथयति न हि तत्र त्वमावेकवचने इत्यस्य प्रवृत्तिरस्ति। तर्हि तत्र तर्कमपि ददाति युक्तिं ददाति नाम अतित्वम् इत्यत्रापि त्वमावेकवचने इत्यनेन एव भवन्तः यदि कथयन्ति एतेन एव अतित्वम् इत्यत्रापि नाम युष्मान् अतिक्रान्तः इत्यत्र अपि त्वमावेकवचने इत्यनेन एव त्वादेशः भवितुम् अर्हति इति न वक्तव्यं। तत्र अस्य प्रवृत्तिः नास्ति। कुतः? तत्र कथयति अग्रे अत्र युष्मद्शब्दस्य बहुत्वविशिष्टे वृत्तेः युष्मान् अतिक्रान्तः इत्यत्र युष्मान् इति बहुत्वविशिष्टवृत्तिः वर्तते नाम तत्र बहुवचने अस्ति। त्वमावेकवचने इति तु एकवचने एव कथयति। सम्यक् किञ्च तस्य उदाहरणमपि त्वाम् इति पठिष्यते अग्रे। एकस्य उक्तौ युष्मदस्मदोः मपर्यन्तस्य त्वमौ स्तः त्वां माम् इत्येवं रीत्या उदाहरणद्वयं साधयिष्यते। सम्यक् परन्तु तद् एकवचने एव कथयति। प्रकृते तु वयं विग्रहवेलायां द्रष्टुं शक्नुमः युष्मान् अतिक्रान्तः तत्र बहुवचनम् अस्ति। एवं खलु बहुवचनसन्दर्भे तु तेन त्वादेशः कर्तुं न शक्यते इति। एवं किल अतएव युष्मान् इति प्रयोगः तत्र श्रूयते। त्वां युवां युष्मान् अन्यथा त्वान् किमपि बहुवचनेपि यदि अयमादेशः भवति स्म किमपि अनिष्टं रूपं लभ्यते स्म। विशेषः एषः अत्र विग्रहे बहुवचनान्तः वर्तते। स्वतन्त्रः चेत् तर्हि तु तत्र एकवचने त्वां द्विवचने युवां बहुवचने युष्मान् इति भवति। सम्यक् अत्र विग्रहे बहुवचनान्तः सः श्रूयमाणः वर्तते। यद्यपि निष्पन्नं यद्रूपं वर्तते तत्र तु कस्यचित् अन्यस्य प्राधान्यं भवति। एवं खलु युष्मच्छब्दस्य प्राधान्यं नास्ति। एवं किल कथयति एकवचनशब्दो हि तत्र एकत्वविशिष्टवृत्तिवाची तत्र नाम क्व त्वमावेकवचने इत्यत्र
तत्र एकवचनशब्दः यः वर्तते सः तु एकत्वविशिष्टवृत्तिवाचकः भवति। कथयति न तु एकवचनसंज्ञक प्रत्ययवाची इति अनुपदमेव वक्ष्यते। न एकवचनसंज्ञक प्रत्ययवाची नास्ति तत् इति तत्सूत्रपठनवेलायामेव अस्माभिः वक्ष्यते। तत्रैव अयं विषयः स्फुटीभविष्यति। एवं खलु। अतः कारणात् प्रकृते त्वमावेकवचने इत्यनेन नाम त्वमावेकवचने इत्यस्य सूत्रस्य स्वकीयस्थाने चारितार्थ्यं वर्तते। अत्र च त्वाहौसौ इत्यस्य स्वकीयं भिन्नं चारितार्थ्यं वर्तते। अत्र त्वम् इत्यत्र यद्यपि तेन वक्तुं शक्येत, परन्तु अतित्वम् इत्यत्र भवितुं नार्हति, यत्र विग्रहवेलायां युष्मान् इति शब्दः बहुवचनान्ततया अथवा बहुवचनरूपेण श्रूयमाणः वर्तते इति। समीचीनम्। अस्तु, नाम तदेव अग्रे यानि सूत्राणि आगमिष्यन्ति तैः सह पठ्यमानानां सूत्राणां तुलनात्मकबुद्धिः अपि भवतु अध्येतॄणाम् इति अधुना आरभ्य एव बीजानाम् आरोपणम् अध्येतॄणां बुद्धौ कुर्वन्नस्ति व्याख्याता। परन्तु अधुना अस्माभिः तु व्याख्यायां यद्यत् सूत्रम् उपस्थितं जायमानं वर्तते तस्य सामान्येन वा अर्थज्ञानम् अर्थदर्शनं कृत्वैव अस्माभिः अग्रे गन्तव्यं, येन तत्सूत्रं प्रति प्राप्तिं यावत् अथवा तत्सूत्रस्य पठनसमये अस्माकं पूर्णतया स्पष्टता स्यात्। तस्मिन् समये पठितं सूत्रं किमर्थम्, अस्मिन् समये च पठितं सूत्रं किमर्थम् इति एतदर्थम्। अस्तु, तर्हि एतावता का स्थितिः अस्ति? त्व अद् अम्, अह अद् अम्। अस्यां स्थितौ इदानीम् अद् अस्ति खलु, तस्य लोपः भवति। तदर्थम् अग्रे सूत्रमत्र आरभ्यते। सूत्रं वर्तते शेषे लोपः इति। एवं किल? पश्यन्तु, इदं सूत्रं पूर्वं वर्तते। कस्मात्? इदम् अस्ति खलु मपर्यन्तस्य वा अथवा त्वाहौसौ इति वा। मपर्यन्तस्य एतस्मात् तु सत्यं पूर्वमेव वर्तते। मपर्यन्तस्य इति 91तमं सूत्रं भवति, शेषे लोपः इति तु 90तमं सूत्रं भवति। भवतु, यदि मपर्यन्तस्य इत्यस्य अपेक्षा नास्ति शेषे लोपः इत्यत्र, अतः तत् पूर्वमेव पठितं। शेषे इति तत्र सप्तमी विभक्तेः एकवचनं भवति। लोपः इति प्रथमान्तं भवति। समीचीनं। तत्र शेषे नाम कः नाम शेषः इति वक्ष्यते। आदौ अत्र किं किम् अनुवर्त्यमानं वर्तते तत् पश्यामः। अष्टन आविभक्तौ इत्यतः विभक्तौ इत्यनुवर्तते। एवं किल? अग्रे कथयति विभक्तौ इति अनुवृत्तं शेष इत्यनेन अन्वेति। शेषे इत्यत्र अन्वयः अथवा सम्बन्धो वर्तते इति भावः। अग्रे कथयति युष्मदस्मदोरणादेशे। इदानीमत्र शेषः नाम कः? एवं खलु, प्रकृते युष्मदस्मदोरणादेशे इत्यस्मात् युष्मदस्मदोः इत्यस्य अनुवर्तनं भवति। तद् सूत्रार्थकरणवेलायां विषयः अस्माभिः इतोपि स्पष्टतया ज्ञास्यते। तत्र सूत्रार्थः कर्तव्यः अस्ति अस्माभिः, परन्तु सूत्रार्थकरणात् पूर्वं पदानि यावन्ति, पदद्वयमेव अस्ति सूत्रे यत् पदद्वयं वर्तते तत् पदद्वयस्य अर्थः कः? लोपः इत्यस्य अर्थः तु ज्ञायते, अदर्शनं, दर्शनं न भवति।
परन्तु शेषः नाम कः अत्र उक्तः वर्तते इति अस्ति विषयः। तर्हि तत्र शेषविषये आदौ व्याख्याता कथयन्नस्ति, पश्यन्तु। युष्मदस्मदोरणादेशे द्वितीयायाञ्च प्रथमायाश्च द्विवचने भाषायां योची इति आत्वयत्वयोः प्राग् उक्तत्वात् तद्विषयातिरिक्तविभक्तिः इह शेषपदार्थः। सम्यक् पश्यन्तु। इदानीं यानि सूत्राणि एतेन ग्रन्थकारेण व्याख्यात्रा यानि परिगणितानि तानि अष्टाध्याय्यामपि पश्यन्तु। किम् एषः उक्तवान् आदौ? युष्मदस्मदोरणादेशे षडशीतितमं सूत्रं वर्तते अष्टाध्याय्यं। तदनन्तरं कथ्यते द्वितीयायाञ्च सप्ताशीतितमं भवति सूत्रमिदं। प्रथमायाश्च द्विवचने भाषायाम् इति अष्टाशीतितमं भवति। योचि इति नवाशीतितमं सूत्रं भवति। 90तमं सूत्रं भवति शेषे। तर्हि इतः पूर्वं यत् सूत्रचतुष्टयं वर्तते तद् कथयति इति आत्वयत्वयोः नाम एतत् सूत्रचतुष्टयेन आत्वम् अथवा यत्वं विधीयते। आत्वयत्वयोः प्राग् उक्तत्वात् तद्विषयातिरिक्तविभक्तिः इह शेषपदार्थः। नाम एतत् सूत्रचतुष्टयेन आत्वं यत्वं च यद् उक्तं तत्र आत्वं कर्तुं यत्वं च कर्तुं सर्वेणापि सूत्रेण तत्र आत्वं क्रियते इति नास्ति, सर्वेणापि सूत्रेण तत्र यत्वं क्रियते इत्यपि नास्ति। तद् तेषां सामान्येन अर्थं विज्ञाय स्पष्टीभविष्यति। एवं खलु? तथापि एतत् सूत्रचतुष्टयेन यद् आत्वम् अथवा यत्वं क्रियते तदर्थं या विभक्तिः निमित्तं भवति तद्भिन्नविभक्तिः तदेव कथयति। प्रागुक्तत्वात् तद्विषयातिरिक्तविभक्तिः इह शेषपदार्थः। नाम इतः पूर्वं सूत्रचतुष्टयाय कार्यं कर्तुं या विभक्तिः परतः अपेक्षिता भवति तद्विभक्तितरविभक्तिः अत्र शेषपदार्थेन अवगम्यते अथवा शेषपदार्थवाच्या वर्तते इति भावः। एवं खलु? तर्हि तत्र एकवारं सामान्येन सरलतया एभिः चतुर्भिः सूत्रैः किं क्रियते इति द्रष्टव्यम्। एवं खलु? युष्मदस्मदोरणादेशे इत्यस्ति किल? रायो हलिति सूत्रानन्तरमेव वर्तते। नाम युष्मदस्मदोः आकारादेशः स्यात् अनादेशे हलादौ विभक्तौ, नाम हलादिविभक्तिः परतः अपेक्षिता वर्तते। तर्हि हलादिविभक्तिः एका लब्धा निमित्ततया एषु चतुर्षु सूत्रेषु। वयं जानीमः सुभ्यां सुप् इत्यादयः हलादिविभक्तयः वर्तन्ते। भिस् भ्यस्। अग्रे तत्र नाम युवाभ्याम् इति रूपं तस्य तेन साधयिष्यते अस्माभिः अग्रे। आवाभ्यां युवाभ्यां। ततः द्वितीयायाञ्च इति अस्ति सूत्रमग्रे। तद् कथयति युष्मदस्मदोः आकारः स्यात् द्वितीयायां त्वां माम् इति रूपद्वयं साधयिष्यते अग्रे। अग्रे सूत्रं वर्तते प्रथमायाश्च द्विवचने भाषायां। तेन किमुच्यते? इह युष्मदस्मदोः आकारान्तादेशः स्यात् तेन आत्वं विधीयते प्रथमायाश्च द्विवचने भाषायाम्। अतः युवाम् इत्येव तत्र उदाहरणं भवति, आवाम् इति वा। एवं खलु? तदनन्तरं योचि इति वर्तते। तत् किं कथयति? अनयोः अर्थात् युष्मदस्मदोः यकारादेशः स्यात् अनादेशे अजादौ विभक्तौ परतः त्वया इति रूपं सिद्धं भवति। एवं खलु? तर्हि
युष्मदस्मदोः इत्यस्य कृते हलादिविभक्तिः परतः अपेक्षिता। द्वितीयायाञ्च इत्यस्य कृते द्वितीया विभक्तिः परतः अपेक्षिता। ततश्च प्रथमायाश्च द्विवचने भाषायाम् इत्यस्य कृते इह युष्मदस्मदोः अकारान्तादेशः स्यात्। आम्, गतसूत्राभ्यां या विभक्तिः तया विभक्त्या एव अत्रापि सम्बन्धः वर्तते। नवाशीतितमं सूत्रं तदर्थम् अजादिः विभक्तिः परतः अपेक्षिता। अनयोः नाम युष्मदस्मदोः आकारादेशः स्यात् अनादेशे अजादौ विभक्तौ परतः इति। तदर्थम् अजादिः विभक्तिः परतः अपेक्षिता भवति। एवं खलु? तर्हि हलादिविभक्तयः अजादयः विभक्तयः अपि अत्र परिगणिताः। एवं खलु? परन्तु अवधानं कर्तव्यं, किं सर्वाः अपि हलादयः विभक्तयः परिगणिताः वा, सर्वाः अपि अजादयः विभक्तयः परिगणिताः वा इत्यत्रापि अवधानं कर्तव्यम्। एवं खलु? अतः अत्र तदेव किमुक्तं व्याख्याता इति इत्यात्वयत्वयोः प्रागुक्तत्वात् द्वित्वविषयाति क्षन्तव्यः प्रागुक्तत्वात् तद्विषयातिरिक्तविभक्तिः इह शेषपदार्थः। एवं खलु? अग्रे कथयति। युष्मदस्मदोः इति चानुवृत्तम् तदाह आत्वयत्वेति। अतः एतादृशसूत्रः पश्यन्तु मूले नाम शेषपदार्थेन यदा अत्र तं सर्वं प्रसङ्गं विज्ञाय सर्वं ज्ञायते ततः इदं ज्ञायते। पश्यन्तु किमुच्यते। आत्वयत्वेति मूले कथयति आत्वयत्वनिमित्तेतरविभक्तौ परतः। तदेव पूर्वं सूत्रचतुष्टयं यद्वर्तते तेन सूत्रचतुष्टयेन यस्यां विभक्तौ परतः कार्यं क्रियते तत् सूत्रचतुष्टयेन आत्वं वा यत्वं वा क्रियते। कथयति आत्वयत्वनिमित्तेतरविभक्तौ परतः युष्मदस्मदोः अन्त्यस्य लोपः स्यात्। युष्मदस्मदोः इत्यनयोः अन्त्यः यः वर्णः वर्तते तस्य लोपः भवति। अन्त्यस्येति व्याख्याता कथयति अलोन्त्यपरिभाषा लभ्यम् इह। लभ्यं नाम अलोन्त्यस्य इति परिभाषाद्वारा एषः अर्थः लब्धः भवति इति। तर्हि वयं किं साधयन्तः स्मः? त्वम् अहम् इति खलु साधयन्तः स्मः। प्रथमाविभक्तेः एकवचनं वर्तते। इतः प्राक्तनस्थितिः अस्माकम् आसीत् त्व अद् अम् अह अद् अम् इत्यत्र तदेव त्व अद् इति एतावान् भागः वस्तुतः युष्मच्छब्दस्य भवति खलु। अह अद् इति च एतावान् भागः युष्मच्छब्दस्य भवति। तत्र त्वाहौ इति आदेशौ कृतौ वर्तेते सः विषयः भिन्नः। एवं खलु? अतः तत्र अन्त्यः कः इति चेत् अन्त्यः दकारः भवति। अद् इत्यत्र यः दकारः अह अद् इत्यत्र च यः दकारः उभयत्र यः अद् इति वर्तते तस्य अन्त्यः यतोहि युष्मच्छब्दस्य एव सः भागः तस्य अन्त्यः दकारः तस्य लोपः भवति। कदा? अम् प्रत्यये परतः। अयञ्च अम् कस्य स्थाने विहितः वर्तते? सोः स्थाने विहितः वर्तते। एवं खलु? केन च विहितः वर्तते? ङप्रथमयोरम् इत्यनेन विहितः वर्तते। सम्यक्। तर्हि प्रथमाविभक्तेः एकवचनम् अस्ति। तर्हि प्रथमाविभक्तेः एकवचनम् इदं यस्य शेषे लोपः इति उच्यमानं वर्तते तत् किं गतसूत्रचतुष्टयेनान्तर्भवति वा? किं कथयति? युष्मदस्मदोरनादेशे अनयोः आकारादेशः स्यात् अनादेशे हलादौ विभक्तौ। अनादेशः तत्र उक्तः। अत्र तु अस्माभिः आदेशः कृतः यद्यपि हलादिः विभक्तिरेव अत्र
इतोपि स्पष्टतायै एतद्विवरणम् अस्माभिः श्रोतव्यमेव अथवा मनसि स्थापनीयमेव इति येन अग्रे स्पष्टता स्यात्। एवं किल? यद्यपि प्रकृते हलादिविभक्तिः सुप्रत्ययः एव परतः वर्तते, परन्तु तस्य स्थाने तु आदेशः कृतः। कः? अम् इति आदेशः। केन? ङे प्रथमयोरम् इत्यनेन। अमादेशानन्तरं च हलादित्वमपि नास्ति। स्थानिवद्भावेन हलादित्वं कल्पयामः इति कोऽपि कथयति चेत् तर्हि तत्र अनादेशे इति वचनसामर्थ्यात् युष्मदस्मदोरनादेशे इत्यस्य अत्र विषयः न सम्भवति। अतः तस्य तु निवृत्तिः जाता। द्वितीयायां च इत्युक्तं युष्मदस्मदोः आकारः स्यात् द्वितीयायां। द्वितीया तु एषा नास्ति एव, अतः द्वितीयायाः प्रसङ्गः नास्ति, एषा तु प्रथमा अस्ति। तदनन्तरं प्रथमायाश्च द्विवचने भाषायाम् इत्युक्तम्। इदं तु द्विवचनं नास्ति, इदं तु एकवचनमस्ति। तदेव खलु तत्र नाम इह युष्मदस्मदोः आकारान्तादेशः स्यात्, परन्तु प्रथमायाः द्विवचने एवं खलु। अतएव तत्र युवाम् आवाम् इति रूपद्वयम् अस्माभिः साधयिष्यते। समीचीनं। योचि किं कथयति? अनयोः नाम युष्मदस्मदोः अकारादेश यकारादेशः स्यात् अनादेशे अजादौ विभक्तौ परतः। यत्र आदेशः न जातः भवेत्। अजादिः अपेक्षिता विभक्तिः, परन्तु आदेशः न स्यात्। अत्र तु आदेशः जातः वर्तते। सुस्थाने अम् इति आदेशः जातः वर्तते। यद्यपि सुस्थाने अम् इति आदेशः जातः वर्तते, तदनन्तरम् अजादिः एषा विभक्तिः लभ्यते, परन्तु अनादेशे तु योचि इत्यस्य प्रवृत्तिः न भवति। अतः गतसूत्रचतुष्टये यद्यदुक्तं वर्तते तत्सर्वम् अपि अत्र सुप्रत्ययपरतः नान्तर्भवति। एवं किल? नान्तर्भवति इति कृत्वैव तत्र तन्नाम शेषकोटौ अत्र प्रथमाविभक्तेः एकवचने त्व अद् अम् ततश्च एवमेव खलु स्थितिः आसीत्। त्व अद् अम् अह अद् अम् इति स्थितिः लभ्यते। नाम अत्र अम् यः वर्तते सः शेषकोटौ अन्तर्भवत्येव। अतः तत्र अत्र युष्मद् अस्मद् इत्यनयोः अन्त्यः यः दकारः तस्य लोपः भविष्यति तावदेव। किं लप्स्यते? त्व अम् अह अम् एवं किल? ततः पररूपं भविष्यति, ततः त्वम् अहम् इति रूपं वयं साधयिष्यामः। पररूपं भविष्यति, ततः पूर्वरूपं भविष्यति। त्व इत्यनयोः पररूपं त्व, अह इत्यनयोः पररूपम् अतोगुण इत्यनेन अह, तदनन्तरं त्व अम् अम् अस्ति खलु परतः। त्व अम् अह अम् इत्यवस्थायां पूर्वरूपं भविष्यति। तद् मूले एव उक्तं वर्तते। ततः त्वम् अहम् इति रूपद्वयं सेत्स्यति, परन्तु ततः पूर्वं व्याख्यात्रा किञ्चित् इतोपि कश्चन विषयः तत्र उच्यमानः वर्तते। कथयति शेषग्रहणम् इह विभक्तिविशेषणं स्पष्टार्थम् एव। अत्र शेषग्रहणं यत् कृतं वर्तते, किं कस्य विशेषणं? विभक्तेः विशेषणं यत् पूर्वमुक्तं तत् स्पष्टतायै एव उक्तं वर्तते। लोपः एतावदपि यदि कथयति चेदपि इष्टसिद्धिः भविष्यति। कुतः कथयति? विशेषविहिताभ्याम् आत्वयत्वाभ्यां तत्र इतः पूर्वम् आत्वं यत्त्वं च विहितं खलु सूत्रचतुष्टयेन। विशेषतया ते विहिताः वर्तन्ते। विशेषविहिताभ्याम् आत्वयत्वाभ्यां स्वविषये बाधसम्भवात्। स्वविषये नाम तेषां यत्र यत्र विषयः वर्तते तत्र
बाधसम्भवात् कस्य बाधसम्भवात् लोपबाधसम्भवात् इति स्पष्टतार्थं भवन्तः योजयन्ति यदि मध्ये, तर्हि इतोपि एषा पङ्क्तिः भवतां सरलतया अवगता भविष्यति। एवं खलु विशेषविहिताभ्याम् आत्वयत्वाभ्यां नाम गतसूत्रचतुष्टयेन स्वविषये लोपस्य बाधः भवति। नाम अत्र आगत्य यदि लोपः इत्यपि कथयति, शेषे लोपः इति कथनापेक्षया लोपः इत्यपि कथयति, तर्हि विशेषविहिताभ्याम् आत्वयत्वाभ्यां नाम गतसूत्रचतुष्टयेन विशेषतया तत्र आत्वं यत्वं च यद्विहितं वर्तते, तस्य आत्वस्य यत्वस्य च स्वविषये नाम तस्य यत्र यत्र प्राप्तिः अथवा यत्र यत्र तस्य कार्यं वर्तते, या आत्वं वा यत्वं वा तत्र लोपस्य बाधसम्भवः भविष्यति। तत्र लोपः इति सूत्रं नाम शेषे लोपः इति अनुक्त्वा तत्र लोपः इत्येव यदि उच्यते तदापि तत्र लोपस्य बाधः भविष्यति, बाधसम्भवः भवति इति विशेषविहितत्वात्। स्वस्थले लोपस्य अपवादत्वं तेषां भविष्यति, विशेषत्वं नाम अपवादत्वं भविष्यति, लोपस्तु उत्सर्गः भविष्यति विशेषविधानसामर्थ्यात्। कथयति इति अहं न कथयन्नस्मि, परन्तु न व्याख्याता कथयन्नस्ति यत् इति अहं न कथयन्नस्मि इति प्रकृतसूत्रे युष्मदस्मद्भ्यां ङसोष् इति सूत्रे च भाष्यकैयटयोः स्पष्टम्। प्रकृतसूत्रे नाम इदं यत् सूत्रम् अस्माभिः पठ्यमानं वर्तते, किं पठ्यमानं वर्तते, शेषे लोपः इत्यत्र, किञ्च युष्मदस्मद्भ्यां ङसोष् इत्यत्र च भाष्ये कैयटे च एषः विषयः उक्तः वर्तते इति भावः, तत्र स्पष्टं वर्तते इति भावः। सम्यक्। अग्रे कथयति अतो गुणे, तदेव एषा प्रक्रिया पूर्वं कथिता एव, त्व अद् अम् अह अद् अम् इत्यवस्थायाम् अतो नाम दकारस्य लोपः, त्व अ अम् अह अ अम् अतो गुणे, त्व अम् अह अम्, तदेव कथयति अग्रे पूर्वयोः अकारयोः पररूपमिति भावः। त्व अम् अह अम् इत्यत्र पूर्वसवर्णदीर्घमाशङ्क्याः अमिपूर्व इति, नाम पूर्वसवर्णदीर्घस्तु न भवति, अम् परतः वर्तते, अतः अमिपूर्वः इत्यनेन पूर्वरूपं भवति, अतः त्वम् अहम् इति रूपद्वयं तत्र भवति सिद्धम्। समीचीनं। तर्हि युष्मदस्मदशब्दयोः एतावता अस्माभिः प्रथमाविभक्तेः एकवचनस्य रूपद्वयं तत्र साधितं वर्तते। सम्यक्। ततः तत्र अग्रे किमुच्यते इति पश्यामः। अत्र शङ्कते नन्विति मूले पश्यामः। ननु त्वं स्त्री आम्, इदानीम् इतः अग्रे कश्चन विशिष्टः विचारः वर्तते। प्रथमाविभक्तेः एकवचनस्य द्विवचनस्य क्षन्तव्यः, प्रथमाविभक्तेः एकवचनस्य रूपम् अस्मदशब्दस्य युष्मदशब्दस्य अस्मदशब्दस्य तु साधितं, परन्तु अत्र केचन सैद्धान्तिकाः विचाराः विचार्यमाणाः वर्तन्ते, ते अस्माभिः श्रोतव्याः। समीचीनं। तत्र कथयति नाम अत्र शङ्कते, किं शङ्कते, नन्विति मूले पश्यन्तु। ननु त्वं स्त्री अहं स्त्री इत्यत्र त्व अहम् अह अहम् अह त्व अम् अह अम् त्व अम् अह अम् एतावती स्थितिः तु अस्माभिः ज्ञायते खलु, कथं कथं प्रक्रिया लब्धा, कथं कथं तत्र दकारस्य लोपः कृतः, पररूपं कृतम्, अतः त्व अम् अह अम् इति स्थिते। परन्तु विवक्षा का अस्ति अधुना, त्वं स्त्री अहं स्त्री, वयं जानीमः यत् युष्मच्छब्दः अस्मच्छब्दः च त्रिषु लिङ्गेषु समानरूपेण भवति। लिङ्गभेदः स्यात् नाम, परन्तु रूपभेदः नास्ति। एवं खलु त्रिषु अपि लिङ्गेषु समानतया श्रूयते।
अस्तु, तदेव कथयति। ननु त्वं स्त्री अहं स्त्री, नाम त्वं शब्दः अहं, त्वम् इति पदम् अहम् इति पदं च पुल्लिङ्गे विवक्षितं केनापि इति चिन्तयन्तु। क्षन्तव्यः, स्त्रीलिङ्गे विवक्षितम् इति चिन्तयामः। तस्य उदाहरणमपि दत्तमेव। त्वं स्त्री असि, अहं स्त्री अस्मि इत्येवं रीत्या क्वापि प्रयोगः जायमानः वर्तते। तत्र इति कथयति, इत्यत्र इति कृत्वा, नाम इति प्रयोगद्वये त्व अम् अहम् इति स्थिते अमि पूर्वः इति परमपि बाधित्वा, व्याख्याता कथयति, अन्तरङ्गत्वादिति तत्र मूले पश्यन्तु। नाम इति पररूपमपि इति किं कथयति, अमि पररूपं परमपि बाधित्वा अन्तरङ्गत्वात् टाप् प्राप्नोति। टिड्ढाणे द्वे सजतग्ने इति पूर्वसूत्रं वर्तते सपादसप्ताध्याय्याम्। अमि पूर्वः इति तु परसूत्रं वर्तते। तर्हि स्त्रीत्वविवक्षायां तत्र त्व अह अम् अह क्षन्तव्यः, त्व अम् अह अम् इत्यत्र अमि पूर्वम् इति परमपि शास्त्रं प्रबाध्य, नाम अमि पूर्वमिति परतः वर्तते कृत्वा बाधित्वा अन्तरङ्गत्वात् टाप् प्राप्नोति। टाप् इति अन्तरङ्गत्वं भजते। कुतः कथयति, अजाद्यतष्टाप् इति टापः परनिमित्तानपेक्षतया, नाम टापः कृते परतः किमपि अपेक्षितमिति नास्ति। पररूपात् अन्तरङ्गत्वं बोध्यं, नाम पररूपस्य पररूपापेक्षया तत्र अन्तरङ्गत्वं वर्तते। अमि इत्यस्य कृते तु अं परतः अपेक्षितं। तदा एव पूर्वपरयोः तत्र पूर्वरूपम् इत्याख्यम् एकादेशं वयं कर्तुं शक्नुमः। टापे तु तथा किमपि नास्ति, परतः किमपि अपेक्षितम् इति नास्ति। अतः टाप् अत्र अन्तरङ्गत्वं भजते। अन्तरङ्गत्वं भजते यदि, तर्हि टापा अत्र भाव्यं खलु। त्व टाप् अम् अह टाप् अम्, तथा चेत् टाप् यदि जातः तदनन्तरं सवर्णदीर्घः त्वा अम् अह अम्, एवं खलु। ततः तदेव अग्रे अपि त्वा अम् अह अम् इत्यवस्थायां पूर्वरूपादिकं विधाय त्वाम् अहम् इति रूपद्वयं स्यात्। अनिष्टं किं, क्व प्रथमाविभक्तेः एकवचने, तत्तु नापेक्षितम्। अतः कथयति अग्रे, अर्धाङ्गीकारेण परिहरति, किञ्चित् अङ्गीकृत्य ततः परं परिहारं करोति। सत्यमिति, सत्यं पूर्णतया नाङ्गीक्रियते, अस्तु प्राप्नोति, सत्यं कथयति, पररूपात् अन्तरङ्गष्टाप् अङ्गीक्रियते, सत्यम्। इह प्रवृत्तिस्तु तस्य नाङ्गीक्रियते इत्यर्थः, परन्तु तस्य अत्र प्रवृत्तिः भवति इति नाङ्गीक्रियते। पररूपं प्रबाध्य अन्तरङ्गत्वात् टाप् भवति इति अङ्गीकुर्मः, अस्तु, परन्तु अत्र तथापि पररूपात् पूर्वमेव तस्य प्रवृत्तिः स्यात् इति नाङ्गीकुर्मः। किमर्थं नाङ्गीकुर्मः, तत्र केचन उपायाः उच्यमानाः वर्तन्ते प्रकृते टापः निवृत्त्यर्थं। नाम टाप् कथम् इतः निवृत्तिं प्राप्नुयात्, तदर्थं केचन उपायाः अत्र वक्ष्यन्ते। तदेव उक्तम्, इह प्रवृत्तिस्तु तस्य नाङ्गीक्रियते इत्यर्थः कथयति। अलिङ्गे युष्मदस्मदी, मूले पश्यन्तु, अलिङ्गे युष्मदस्मदी तेन स्त्रीत्वाभावान्न टाप् इति प्रथमं समाधानं दत्तं वर्तते। अस्य आदौ एव सरलार्थं कथयामि, पश्चात् व्याख्यायाम् अवतरिष्यामः। भाष्ये उक्तं, भोः युष्मच्छब्दः अस्मच्छब्दः इत्यनयोः यत्किमपि लिङ्गं नास्ति। लिङ्गमेव यदि किमपि नास्ति तर्हि तस्य स्त्रीलिङ्गत्वमपि नास्ति। स्त्रीलिङ्गत्वं यदि नास्ति तर्हि तस्मात् कथं वा टाप् प्रयोक्तुम् अथवा टाप्
विधातुं शक्यते। अतः अत्र टाप् न भविष्यति। त्वम् अहम् इति रूपद्वयं स्वीकरोतु, एतदेव सर्वत्र भवति। तेन सह विशेष्यत्वेन स्त्रियं योजयतु, पुरुषं योजयतु, नपुंसकं वा योजयतु, त्वम् अहम् इत्येव रूपं भविष्यति इति भाष्ये उक्तं वर्तते। अनयोः लिङ्गत्वं न भवति, अतः सम्पन्ना नाम समस्यायाः परिहारः जातः। सम्यक्। एतत् समाधानं व्याख्याता कथम् उपस्थापयन् अस्ति तदपि पश्यामः। कथयति साम आकम् इति सूत्रे भाष्ये पठितमेतत्। सामाकम् इति सूत्रस्य भाष्यम् यदि पश्यामः तत्र ज्ञायते, तत्र इदम् अलिङ्गे युष्मदस्मदी नाम युष्मत् शब्दः, युष्मत् इति शब्दस्वरूपम्, अस्मद् इति शब्दस्वरूपं च अलिङ्गं भवति, न विद्यते लिङ्गं यस्य इति। ततः अग्रे कथयति सामाकमिति सूत्रभाष्ये पठितमेतत्। तदनन्तरं कथयति युष्मदस्मदी इति शब्दस्वरूपपरत्वान् नपुंसके इति। युष्मदस्मदी इति शब्दस्वरूपपरत्वात् नपुंसके, शब्दस्वरूपपरत्वादेव च त्यदादीनि सर्वैर्नित्यम् इति एकशेषोऽपि न। एवं खलु, नाम शब्दस्वरूपपरत्वात् नपुंसकत्वं नाम सामान्यनपुंसकत्वं तु एतेषां स्वीक्रियते इति भावः। येषां शब्दानां यत्किमपि लिङ्गं न भवति ते शब्दाः सामान्यतया नपुंसकलिङ्गे व्यवह्रियन्ते कथञ्चित्, यद्यपि तदपि तेषां स्वकीयं लिङ्गं नास्ति। यथा अव्ययानि भवन्ति, अव्ययानां यत्किमपि लिङ्गं नास्ति, परन्तु सामान्यतया नपुंसकलिङ्गे व्यवह्रियन्ते तावत्। नाम पुल्लिङ्गं स्त्रीलिङ्गं विशेषेण तेषां न भवति इति भावः। कथयति अग्रे शब्दस्वरूपपरत्वादेव च त्यदादीनि सर्वैर्नित्यम् इति एकशेषोऽपि न। तथा नास्ति, तथा नास्ति, पश्यन्तु। अलिङ्गमेव मया किञ्चित् अन्यथा व्याख्यातं, परन्तु वस्तुतः स्वारस्यम् अत्र किम् अस्ति व्याख्यातुः कथनस्य तत् श्रूयताम्। युष्मदस्मदी नाम भाष्ये यद्वाक्यं प्रयुक्तं वर्तते अलिङ्गे युष्मदस्मदी, भोः यदि अत्र लिङ्गमेव नास्ति तर्हि युष्मदस्मदी इति नपुंसकलिङ्गत्वेन कथं प्रयोगः क्रियते भाष्यकारेण? प्रथमः आक्षेपः अत्रैव उत्पद्यते। एवं खलु आक्षेपः युज्यते किल? यतोहि नपुंसकलिङ्गे यथा अस्माभिः प्रक्रिया पठिता, पठिष्यते च हलन्तनपुंसकलिङ्गे, तत्र औ स्थाने इ इति आदेशः भवति। यथा जगतशब्दस्य रूपाणि भवन्ति खलु, जगत्, जगति, जगन्ति, तदेव अत्रापि तद्वत् युष्मदस्मदी इति जगती इतिवत्। तर्हि अत्र कथं नपुंसकत्वं तद्विषये उक्तवान् किं समाधानं व्याख्याता किं प्राक्तनपङ्क्तिं पश्यन्तु। युष्मदस्मदी इति शब्दस्वरूपपरत्वात् नपुंसके, नाम तयोः शब्दस्वरूपम् अत्र गृहीतं वर्तते निर्देशार्थं तावदेव, अतः नपुंसकत्वेन व्यवहारः कृतः वर्तते इति। यद्यपि युष्मदस्मदी इति रूपं क्वापि भवति वा? क्वापि न भवति। युष्मद् अस्मद् इत्यनयोः तु युवाम् आवाम् इति एव च रूपं तत्र भवति द्विवचने। अत्र तु शब्दस्वरूपस्य निर्देशकथनाय नपुंसकत्वम् आश्रितं वर्तते इति भावः इति आशयः वर्तते। अत्र अग्रे कथयति शब्दस्वरूपपरत्वादेव च, नाम शब्दस्वरूपपरत्वम् अत्र गृहीतं वर्तते इति कृत्वा त्यदादीनि सर्वैर्नित्यम् इति एकशेषोऽपि न इति। नाम अत्र युष्मदस्मदी, अत्र अनयोः एकस्य शेषः भवेत्। त्यदादीनि सर्वैर्नित्यं नाम सर्वैः समस्यन्ते नित्यतया तत्र एकशेषश्च भवति। तर्हि
युष्मदस्मदी इति वक्तव्यापेक्षया एकस्य शेषं विधाय अस्मदी इति वा वक्तव्यं, युष्मदी इति वा वक्तव्यम्। यद्यपि त्यदादिषु मिथस्सोः उक्तौ यत्परं तच्छिष्यते इति अग्रे पठिष्यते अस्माभिः। द्वयोः त्यदाद्योः समासः यदि कर्तव्यः तर्हि त्यदादिक्रमे यः परतः भवति सः शिष्यते इति अग्रे वक्ष्यते। तर्हि अत्रापि यदि तथा स्यात् तर्हि उभयोः द्वयोः कस्यचन एकस्य एव शेषः खलु स्यात्, मानव। अतः तत्र उक्तम् इति एकशेषोऽपि न, अतः कृत्वा एव भाष्यस्य प्रयोगे युष्मदस्मदी इत्यत्र एकशेषोऽपि न भवति। कुतः? अत एव भाष्यप्रयोगः, भाष्यप्रयोगसामर्थ्यात् अतः एव तत्र एवम् अस्माभिः अवगन्तव्यम् इति भावः। समीचीनं। तेन किमायातं कथयति? तेनेति नाम मूले पश्यन्तु, तेन स्त्रीत्वाभावान् नटा नाम अलिङ्गत्वेन इत्यर्थः। नाम भोः अत्र युष्मच्छब्दस्य अस्मच्छब्दस्य च यत्किमपि लिङ्गं नास्ति, यत्किमपि लिङ्गं नास्ति इति कृत्वा स्त्रीलिङ्गमपि नास्ति, स्त्रीलिङ्गमपि यदि नास्ति तर्हि प्रकृते तत्र टाप् अपि भवितुं नार्हति इति एकं समाधानम् उक्तम्। इदानीं समाधानम् अन्यदपि उक्तं वर्तते मूले, परन्तु ततः पूर्वं व्याख्यात्रा केचन विषयाः उच्यमानाः वर्तन्ते, ते अस्माभिः ज्ञातव्याः सम्यक्। किमर्थञ्च समाधानद्वयं वक्तुम् आपतितम् इति अनुपदमेव स्पष्टं भविष्यति। एकेन एव समाधानेन दोषः परिष्कृतः खलु। तर्हि एकं समाधानम् उक्त्वा तत्र मूले पश्यन्तु, यद्वा इत्युक्तं, यद्वा इति उक्त्वा अथवा इदमपि समाधानं तत्र स्वीकर्तुं शक्यते। किमर्थं च द्वितीयं समाधानं? वैयाकरणाः तु गौरवं न कुर्वन्ति। एकवारं समाधानं जातं चेत् जातं, तर्हि पुनः तत्रैव समाधानाय पुनः वचनान्तरम् अथवा तत्र पङ्क्त्यन्तरं वक्तव्यम् इति कुतः? तत्सर्वमपि अनुपदमेव अग्रे स्फुटीभविष्यति सद्यः। एकं समाधानं सम्यक्तया विज्ञाय किम् अग्रे व्याख्याता कथयन् अस्ति इति दत्तचित्ताः सन्तः शृणुमः। कथयति, ननु ङे प्रथमयोरम् इति सूत्रे भाष्ये पुंसि युष्मान् अस्मान् इत्यत्र तस्मात् छसो नः पुंसि इति नत्वस्य सिद्धत्वात् शसो न इति नत्वविधिवैयर्थ्यमाशङ्क्य, एवं खलु? अवधानं कुर्वन्तु, युष्मान् अस्मान् तत्रापि स इति लभ्यते अन्ते, एवं खलु? शसः स, तस्य नत्वं भवति, यथा रामान् कृष्णान् इत्यादिषु भवति तद्वत्, एवं खलु? तर्हि कथयति इति सूत्रे भाष्ये पुंसि युष्मान् अस्मान् इत्यत्र तस्मात् छसो नः पुंसि इति नत्वस्य सिद्धत्वात्, नाम तत्र नत्वं यद् वर्तते तत् तस्मात् छसो नः पुंसि इत्यनेन एव खलु सिद्ध्यति। शसो न इति नत्वविधिवैयर्थ्यमाशङ्क्य, एवं खलु? तत्र शसो न इत्यनेन तत्र नत्वं कर्तव्यं, तस्य विधेस्तु वैयर्थ्यं भवति। किमर्थं? युष्मात् छसो नः पुंसि तस्मात् छसो नः पुंसि इत्यनेन एव खलु सिद्ध्यति, वा न वा? किञ्च तदेव शसो न इति अपि सूत्रमस्माभिः अग्रे पठिष्यते। तत्र तस्यापि अर्थः स्फुटः भविष्यति। इदञ्च सूत्रं प्रथमपादस्य, नाम सप्तमाध्याये प्रथमपादस्य 29तमं सूत्रं भवति। आभ्याम् अर्थात् युष्मदस्मद्भ्यां शसो नः स्यात्, युष्मान् अस्मान् इति रूपं साधयिष्यते तत्र। तर्हि कथयति, नाम तत्र भाष्ये उक्तं तेन, नाम
तस्मात् शसोनः पुंसि इत्यनेनैव सिद्धिः भवितुमर्हति खलु। शसोन इति कुतः आरभ्यते इति कथयति। शसोन इति नत्वविधिवैयर्थ्यमाशङ्क्य कथयति। स्त्रियां नपुंसके च युष्मान् ब्राह्मणीः पश्य, अस्मान् ब्राह्मणीः पश्य, युष्मान् ब्राह्मणकुलानि पश्य, अस्मान् ब्राह्मणकुलानि पश्य इत्यत्र नत्वार्थं शसोन इति नत्वविधानम् इत्यादि स्थितम्। नाम भोः शसोन इत्यस्य अपेक्षा वर्तते। यतोहि स्त्रियां नपुंसकलिङ्गे वा युष्मान् अस्मान् इत्येव प्रयोगः अपेक्षितः। तस्मात् शसोनः पुंसि इति पुंलिङ्गे तु नत्वं कुर्यात्, स्त्रीलिङ्गे कथं, नपुंसकलिङ्गे च कथं न कुर्यात्। अतः तत्र शसोन इति अपेक्षितम्। अग्रे च अत्र किं किं वक्तुम् इच्छति व्याख्याता, किं किम् अग्रिमपङ्क्तिं प्रति उक्त्वा, किं किम् उक्त्वा अग्रिमपङ्क्तिं प्रति नयन्नस्ति मूलस्थां पङ्क्तिं, तत्सर्वं वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः 40तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।